इन्दो महेतन ऊर्मिन्न बिभ्रदर्शसि अभिदेवाङ्गयास्याः मति जुष्टो धिया हितः सोमो हिन्वे परावति विप्रस्य धारय कविः अर्यम् देवेषु जागृभिः सुतगे एति पवित्र सोमो जाति वितर्षणिः स नः पवस्ववाजगश्चक्राणश्चारुमध्वरम् बर्हिष्माङ्गाविवासति स नो भगाय वाजपे विप्रवीरः सदा वृधः सोमो देवेष्वयमत् स नो अद्य वसुत्तगे क्रतुविद्गातु वित्तमः वाजम् जयशुश्रवो बृहत् सपवस्वमदाय कण्डचक्षा देववीतगे इन्दविन्द्राय पीतगे स नो अर्षाभिधूत्या अन्तमिन्द्राय तोषसे देवान् सखिभ्य आवरम् उत त्वामारुणम् भजङ्गोभिरन्योमदायकम् विनो रागे दुरो वृधि मर्त्यो पवित्रमक्रमेद्वाजेधुरन्नयामनि इन्दुर्देवेषु पत्यते समे सखायो अस्फरन् वने क्रीडन्तमत्यविम् इन्दुम् नावा आनुषत तया पवस्वधारजाजया पीतो विचक्षसे इन्दो स्तोत्रे सुवीर्यम् असृग्रम् देववीतगेत्या असकृत्या इव क्षरन्तः पर्वता वृथाः परिष्कृता सगिन्धभो योषे पवित्र्यावती वायुम् सोमा असृक्षत एते सोमा सगिन्धवः प्रयस्वन्तश्च मोसुताः इन्द्रम् वर्धन्ति कर्मभिः आधा आवतासु हस्तः शुक्रा गृह्णीतमन्थिना गोभिः श्रीणीतमत्सरम् सपवस्वधनञ्जयप्रयन्ताराध सोमः अस्मभ्यम् सोमगातुवित् एतम् वृजन्ति मर्घ्यम् पवमानम् दशक्षिपाः इन्द्राय मत्सरम् वदम् अया सोमः सुकृत्यया महश्चेदभ्यवर्धत मन्दानवदृशायते कृतानीनस्य कर्ता चेतम् तेजस्युतर्हणा ऋणा च धृष्णश्च यते आत्सोमगिन्द्रियो रसो वज्रः सहस्रसा भूवत् उक्थम् यदस्य जायते स्वयम् कविर्विधर्तरि विप्राय रत्नमिच्छति यदि मर्मृज्यते धियाः शिशासतो रगीणाम् वाजेष्वर्वतामिव भरे एषु जिग्जुषामसि तन्त्वा दृम्णानि बिभ्रतम् सधस्थे एषु महो दिवः चारुम् सुकृत्यगे महे संवृक्तधृष्णमुख्यम् महामाहिव्रतम् मदम् शतम् पुरोरुक्षणिम् अतस्त्वा रजिमभिराजानम् सुक्रतो दिवः सुपर्णो अव्यथिर्भरत् विश्वस्माहित्स्वर्दृशे साधारणम् रजस्तुरम् गोपावृतस्य बिर्भरत् अथा हिन्वानगिन्द्रियम् जायो बहित्वमानशे अभिष्टिकृद्विचर्षणिः पवस्ववृष्टिमासु नोपामोर्मिन्दिवस्परि अयक्ष्मा बृहतीरिषाः तया पवस्वधारजाजया गाव इहागमन्ने जन्याः स उपनो गृहम् घृतम् पवस्वधारया यज्ञेषु देववीतमः अस्मभ्यम् वृष्टिमापव स न ऊर्जेव्या अव्ययम् पवित्रम् धावधारया देवाससृणवह्निकम् पवमानो अशिष्य तद्रक्षांस्य पजङ्घनत्
पत्नवद्रोचयन् रुचाः उत्ते शुष्मा आसगीरते सिन्धोर्मेरीवस्वनः बाणस्य योदयापविम् वसवेतमुदीरते तिस्रो वाचो मखस्युवाः यदव्यगेषि सानवी अव्यो वारे परिप्रियम् हरिम् हिन्वन्त्यग्रीभिः पवमानम् मधुश्च्युतम् आपवस्वमदिन्तमपवित्रम् धारया कवे अर्कस्य योनिमासदम् सपवस्वमदिन्तमगोभिरञ्जानो अक्तुभिः इन्दविन्द्राय पीतगे अध्वर्यो अध्रीभिः सुतम् सोमम् पवित्र आसृज पुनीहीन्द्राय पातवे दिवः पीयूषमुत्तमम् सोममिन्द्राय वज्रिणे सुनोता मधुमत्तमम् तवत्यगिन्दो अन्धसो देवा मधोर्यश्नते पवमानस्य मरुताः त्वम् हि सोमवर्धयन् सुतो मदाय भूर्णये कृशन् स्तोतारमूतये अभ्यर्षविचक्षणपवित्रम् धारया सुतः अभिवाजमुतश्रवाः परिद्युक्षः सनद्राजर्भरद्वाजम् नो अन्धसा सुवानो अर्षपवित्र तव प्रत्नेभिरद्वाभिरव्यो वारे परिप्रियः सहस्रधारो यात्तना चतुर्नयस्तमीङ्खयेन्दो न दानमीङ्खय वधैर्वधस्तमीङ्खय निशुष्मा विन्दवेषाम् पुरुहूतजनानाम् यो अस्माम् आदिदेशति शतन्न इन्द्रपूतिभिः सहस्रम् वासुचीनाम् पवस्त्वमम् हयद्रयिः उत्ते शुष्मा आसो अस्थूरक्षो भिन्दन्तो अद्रिवः मृतस्वजाः परिस्पृधाः अजानि जग्भिरोजसारथसङ्गेधने हिते स्तवा अबिभ्युषा हृदा अस्य व्रतानि नाधृषे पवमानस्य दूढ्या हृदगस्त्वा प्रतन्यति तम् हिन्वन्तिमदच्युतम् हरिम् नदीषु वाजिनम् इन्दुमिन्द्राय मत्सरम् अस्य प्रत्नावनद्युतम् शुक्रम् दूदुह्रे अह्रायः पयः सहस्रसामृशम् अयम् सूर्यजिवोपदृगयम् सरांसि धावति सप्तप्रवत आदिवम् अयम् विश्वानि तिष्ठति पुनानो भुवनोपरि सोमो देवो न सूर्याः परीणो देववीतगे वाजाङ्गर्षसि गोमतः पुराण इन्दविन्द्रयुः यमैयवन्नो अन्धसा पुष्टम् पुष्टम् परिस्रव सोमविश्वा च सौभगा इन्दो यथा तपस्तपो यथा ते जातमन्धसः निबर्हिषि प्रिये सदः उत नो गोविदश्ववित्पवस्व सोमान्धसा मक्षूत मेभिरहभिः योजिनाति न जीयते हन्ति शत्रूमभीत्य सपवस्वसहस्रजित् परिसोमरतम् बृहदाशुः पवित्रे अर्षति विघ्नन् रक्षांसि देवयुः यत्सोमो वाजमर्षति शतम् धारा अपस्युवाः इन्द्रस्य सख्यमा विशन् अभित्वा योषणो दश जारन्न कन्यानूषत भृज्यसे सोमसातये त्वमिन्द्राय विष्णवे स्वातुलिन्दो परिस्रव नृन् स्तोतॄन् पाह्यम् हसः
प्रतेधारा असश्चतो दिवो नयन्ति वृष्टजाः अच्छावाजम् सहस्रिणम् अभिप्रियाणिकाव्या विश्वा चक्षाणो अर्षति हरिस्तुञ्जान आयुधा समर्वजान आयुभिरिभो राजे एव सुव्रतः शेनो नवं सुषीदति स नो विश्वा दिवो वसूतो पृथिव्या अधि पुनानगिन्दवाभर तरत्समन्दीधावति धारा सुतस्यान्धसः तरत्समन्दीधावति वसुस्रावे एतवसूनाम् मर्तस्य देव्यवसः तरत्समन्दीधावति वसुस्रयोः पुरुषम् चोरासहस्राणि दद्महे तरत्समन्दीधावति आययोस्त्रिंशतन्तना सहस्राणि च दद्महे तरत्समन्दीधावति पवस्वगोजिदश्वजिद्विश्वजित्सो मरण्यजित् प्रजावद्रत्नमाभर पवस्वाभ्यो अदाभ्यः पवस्वौषधीभ्यः पवस्वधिषणाभ्यः त्वंसो मपवमानो विश्वानि दुरितातर कविः सीदनिबर्हिषि पवमानस्वर्विदो जायमानो भवो महान् इन्दो विश्वा अभेदसि प्रगायत्रेण गायत पवमानम् वितर्षणिम् इन्दुम् सहस्रचक्षसम् तन्त्वा सहस्रचक्षसमथो सहस्रभर्णसम् अतिवारमपाविशुः अतिवारान् पवमानो अशिष्यदत्कलशाम् अभिधावति इन्द्रस्य हार्द्या विशन् इन्द्रस्य सोमराधतेषम् पवस्व विचर्षणे प्रजावद्रेत आभरा अयावीते परिस्रवयस्ता इन्दो वदेष्वा अवाहन्नवतीर्नव पुरः सद्य युत्थाधीये दिवो दासायशम्बरम् अधत्यम् दुर्वशीयतुम् परेणो अश्वमश्वविद्गोमदिन्दो हिरण्यवत् क्षरा सहस्रिणीरिषाः पवमानस्य ते वयम् पवित्रमभ्युन्दतः हित्वमावृणीमहे एते पवित्रमूर्मयोभिक्षरन्ति धारया तेभिर्नः सोममृणय स नः पुनान आभररजिम् वीरवतीमिषम् येषानः सोम विश्वताः एतमुत्यन्दशक्षिपो मृजन्ति सिन्धुमातरम् समादित्येभिरक्षत समिन्द्रेणोत वायुना सुतगेति पवित्र संसूर्यस्य रश्मिभिः स नो भगाय वायवे पूष्णे पवस्वमधूमान् तारुर्मित्रे वरुणे च उच्चाते जातमन्धसो दिविषद्भूम्याददे उग्रम् शर्म महिश्रवाः येना विश्वा अन्यर्य आद्युम्नानिमानुषाणाम् शिषा आसन्तो वनामहे स न इन्द्रायगज्जवे वरुणाय मरुद्भ्याः हरिवो वित्परिस्रव उपोषु जातमप्तुरङ्गोभिर्भङ्गम् वरिष्कृतम् इन्दुम् देवायाशिषुः तमिद्वर्धन्तु नो गिरो वत्सम् संशश्वरीरिव यगिन्द्रस्य हृदम् सनीः हर्षाणः सोमशङ्गवे धुक्षस्व पिप्युषीमिषम् वर्धा समुद्रमुख्यम् पवमानो अजीजनद्विपश्चित्रम् न तन्यतुम् ज्योतिर्वैश्वानरम् बृहत् पवमानस्य तेरसो मदो राजन्नदुच्छुनः विवारमम् जामर्षति पवमानरसस्तव दक्षो विनाजति द्युमान् ज्योतिर्विश्वम् स्वर्दृशे
दस्ते मदोवरेण्यस्तेनापवस्वान्धसा देवावीरघशंसः जग्भर्वत्रमामित्रिजंसस्तर्वाजं दिवे दिवे गोषाको अश्वसा आसी सम्मिष्ट्रो अरुषो भवसोपस्थाभिर्नधेनुभिः सीदञ्छेनो न योनिमा सपवस्वय आविथेन्द्रम् वृत्राय हन्तवे तद्विवांसम् बहीरपः सुवीरा आसो वयन्धनाजगे हेमसोममीढ्वः पुनानो वर्धनो गिराः पोता आसस्तवावसा स्याम वन्वन्त आमुराः सोमव्रतेषु जागृहि अपघ्नन्पवते मृधोपसोमो अराम्नः गच्छन्निन्द्रस्य निष्कृतम् महो नो राज आभरपवमानजहीमृधाः रास्वे इन्दो वीरपद्यशाः तत्त्वा शतम् च नः कृतो राधोदित्सन्तमामीनन् यत्तो नानो माखस्यसे पवस्वेन्दो वृषा सुतः कृधीनो यशसो जने विश्वा अपद्विषो जहि अस्य ते सख्ये वयम् तवे इन्दोद्यम् न उत्तमे सा सह्याम प्रतन्यतः याते भीमान्यायूधातिग्मानि सन्ति दूर्वर्णे रक्षा समस्य नो निदः एते आसृग्रमिन्दवस्तिरः पवित्रमाशवः विश्वा अन्यभिसौभागा विघ्नन्तो दुरिता पुरुषुगातो कायवाजिनाः तना आकृण्वन्तो अर्वते कृण्वन्तो वरीवो कवेभ्यर्षन्ति सुष्टुतिम् इळामस्मभ्यम् संयतम् असाव्यम् शुर्मदायाप्सु दक्षो गितिष्ठाः श्येनो न योनिमासदत् शुभ्रमन्थो देववातमप्सु धूतो नृभिः सुतः स्वदन्तिकावः पयोभिः आदिमश्वन्नहेतारोषु शुभन्नमृताय मध्वोरसं सतवादे यास्ते धारा मधुश्च्युतो सृग्रमिन्द ऊतये ताभिः पवित्रमासदः सो अर्षेन्द्राय पीतये तिरोरोमा अन्यव्यया सीदन्यो नावनेष्वा त्वमिन्दो परिस्रवस्वादिष्ठो अङ्गीरोभ्यः रिवो विद्धृतम् पयाः अयम् वितर्षणिर्हितः पवमानः सते एतति इन्वान आप्यम् बृहत् एष वृषा वृषव्रतः पवमानो अशस्तिः करद्वसूनिदाशुषे आपावस्वतः स्त्रिणम् रयिङ्गोमन्तमश्विनम् रुष्चन्द्रम् पूरस्पृहम् एषस्य परीषित्यते मृज्यमान आयुभिः पुरुगायः कविक्रतुः सहस्रोतिश्शतामाघो विमानो रजसः कविः इन्द्राय पवते मदाः गिराजात इह स्तुत इन्दुरिन्द्राय धीयते गिर्यो नावसतावीव पवमानः श्रुतो नृभिः सोमो वाजमिवासरत् चमोषुषक्मानासदम् तन्त्री पृष्ठे त्रिबन्धुरे रथे युञ्जन्ति जातवे ऋषीणाम् सप्तधीतिभिः तंसोतारोधनस्पृतमाशुम् वाजाय जातवे हरिम् घिनोत वाजिनम् आविशन् कलशम् सुतो विश्वा अर्षन्नभिश्रियाः शूरो न गोषु तिष्ठति आतागिन्दो मदाय कम्पयो दुहन्त्याजवाः देवा देवेभ्यो मधु आनः सोमम् पवित्र आसृजता मधुमत्तमम् देवेभ्यो देवश्रुत्तमम् एते सोमाः असृक्षत गृणानाश्रवसे महे मदिन्तमस्य धारया
अभिगव्यानि वीतये नृन्नापूनानो अर्षसि सनत्वाजः परिस्रव उत नो गोपातीरिषो विश्वा अर्षपरिष्टुभाः गृणानो जमदग्निना पवस्व वाचो अग्र्यः सोमा चित्राभिरूतिभिः अभिविश्वा निकाव्या तं सामुद्रिया अपो अग्र्यो वाच ईरगन् पवस्व विश्वमेजय तुभ्येमा भुवना कवे महिम्ने सोमतस्थिरे तुभ्यमर्षन्ति सिन्धवः प्रते दिवो न वृष्टयो धारा आयन्त्य सश्चताः अभिशुक्रामुपस्थिरम् इन्द्रायेन्दुम् पुनीतनोऽग्रम् दक्षायसादनम् ईशानम् वीतिराधसम् पवमानऋतः कविः सोमः पवित्रमासदत् दधः स्तोत्रे सुवीर्यम् आपवस्वतः स्त्रिणम् रयिम् सोमसुवीर्यम् अस्मे श्रवांसि धारय इषमोर्जम् च पिन्वसगिन्द्रायमत्सरिन्तमः चमोष्वानिशीदसि सुत इन्द्राय विष्णवे सोमः कलशे अक्षरत् मधुमाङ्गस्तु वाजवे एते आसर्ग्रमाशवोतिः परांसि बभ्रवाः सोमारतस्य धारय इन्द्रम् वर्धन्तो अप्तुरः कृण्वन्तो विश्वमार्यम् अपघ्रन्तो अराम्नः सुता अनुस्वमारजोऽभ्यर्षन्ति बभ्रवाः इन्द्रम् गच्छन्त इन्दवः अजापवस्वधारजासूर्यमरोदयः गानो मानुषीरपः अयुक्तशूरकेतशम्पवमानो मनावधि अन्तरिक्षेण जातवे उतत्याहरितो दशसूरो अयुक्तजातवे इन्दुरिन्द्रगिति ब्रुवन् परीतो वाजवे सुतम् गिर इन्द्रायमत्सरम् अञ्जो वारेषु सिञ्चत पवमानपितारयिभस्मभ्यम् सोमदुष्टरम् यो दूनाशो वनश्यत अभ्यर्षसहस्रिणम् रयिङ्गोमन्तमश्विनम् अभिवाजमुतश्रवाः सोमो देवो न सूर्योद्रिभिः पवते सुतः तथा नः कलशे रसम् एते धामान्यार्या शुक्रारतस्य धारया वाजम् गोमन्तमक्षरन् सुता इन्द्राय वज्रिणे सोमासो दध्या शिरः पवित्रमत्यक्षरन् मधुमत्तमो रागे अर्षपवित्र आ मदोजो देववीतमः तमीमृजन्तायवो हरिम् नदीषु वाजिनम् इन्दुमिन्द्रायमत्सरम् आपवस्व हिरण्यभदश्वावत्सोमवीरवत् वाजङ्गोमन्तमाभर परिवाजेन वाजयुमं यो वारेषु सिञ्चत इन्द्राय मधुमत्तमम् कविं मृजन्ति मर्जम् धीभिर्विप्रा अवस्यवाः वृषाकनिक्रदर्शति वृषणम् धीभिरप्तुरम् सोमामृतस्य धारया मते विप्राः समस्वरन् पवस्वदेवायुषगिन्द्रम् गच्छतु ते मदाः
वायुमारोहधर्मणा पवमाननितो ओषसे रगिंसो ओमश्रवाय्यम् प्रियः समुद्रमावीशा अपघ्नन् पवसे मृधः क्रतुवित्सो ओममत्सरः नुदस्वादे एव युञ्जनम् पवमाना असृक्षत सोमा शुक्रासगिन्दावः अभिविश्वानि काम्या पवमानास आशवः शुभ्रा असृग्रमिन्दवः घन्तो विश्वा अपद्विषाः पवमाना दिवस्पर्यन्तरिक्षादसृक्षत पृथिव्या अधिसानवी पुनानः सोमधारगेन्दो विश्वा अपस्रिधाः जहि रक्षांसि सुक्रतो अपघ्नन् सोमरक्षसोऽभ्यर्षकनिक्रदत् यमन्तं शुष्ममुत्तमम् अस्मे वसूनिधारय सोम दिव्यानि पार्थिवा इन्दो विश्वा अनिवार्या वृषासो मध्यमासि वृषा देव वृषव्रतः वृषा धर्माणि दधिषे वृष्णस्ते वृष्णं शपो वृषापनं वृषामदाः सत्यं वृषन् वृषेदसि अश्वो न चक्रतो वृषा सङ्गागिन्दो समर्वतः विनो रागे दुरो वृधि असृक्षत प्रवाजिनो गव्यासो मासो अश्वजा शुक्रासो वीरजाशवः शुम्भमानार्तायुभिर्यमानागभस्त्योः पवन्ते वारे अव्यये ते विश्वा दाशुषे वसु सोमा दिव्यानि पार्थिवा पवन्तामान्तरिक्षा पवमानस्य विश्ववित्रते सर्गा असृक्षत सूर्यस्येव न रश्मयाः केतुं कृण्वन्ति वस्परि विश्वा रूपाभ्यर्षसि समुद्रः सोमपिन्वसे इन्दानो वाचमिष्यसि पवमानविधर्मणि अक्रान्देवो न सूर्याः इन्दुः पविष्टचेतनः प्रियः कवीनां मती सृजदश्वं रथीरिव ऊर्मिर्यस्ते पवित्र आदे वावीः पर्यक्षरत् सीदन् ऋतस्य योनिमा स नो अर्ष पवित्र आमदो यो देववीतमः इन्दविन्द्राय पीतये इषेपवस्वधारय वृज्यमानो मनीषिभिः इन्दो ऋचाभिगायैः पुनानो वदेवस्कृध्योर्जञ्जनाय गिर्वणः हरे सृजान आशिरम् पुनानो देववीतय इन्द्रस्य याहि निष्कृतम् यतानो वाजिभिर्यतः प्रहिन्वानासगिन्दवोच्छा समुद्रपाशवः धिया जूता असृक्षत धर्मजानास आयवो वृथा समुद्रमिन्दवः अग्मन् ऋतस्य योनिमा परिणो याश्चस्मयुर्विश्वावसून्योजसा पाहि नः शर्म वीरवत् विमातिवह्निरेतशः पदं योजानऋक्मभिः प्रगत्समुद्र आहीतः आयद्योनिं हिरण्ययमाशुर्ऋतस्य सीदति जहात्यप्रचेतसः अभिवेनानुषते यक्षन्त्यप्रचेतसः मज्जन्त्यवीचेतसः इन्द्रायेन्दो मरुत्वते पवस्व मधुमत्तमः ऋतस्य योनिमासदम्
तन्त्वा विप्रावचो विदः परिष्कृण्वन्ति वेधसाः सन्त्वा मृजन्त्यायवाः रसन्ते मित्रो अर्यमा पिबन्ति वरुणः कवे पवमानस्य मरुताः त्वं सोमविपश्चितं पुनानो वाचमिष्यसि इन्दो सहस्रभर्णसम् उतो सहस्रभर्णसं वाचं सोममखस्युवम् पुनानगिन्दवाभर पुनानगिन्दवेषां पुरुहूतजनानाम् प्रियः समुद्रमावीश विद्युतत्यारुचापरिष्टोभन्त्याकृपा सोमाश्शुक्रागवाशिरः इन्द्रानो हेतृभिर्यत आवाजं वाज्यक्रमीत् सीदन्तो वनुषो यथा रथक्सोमस्वस्तगे सञ्जग्मानो दिवः कविः पवस्व सूर्यो दृशे।